हि अष्टोत्तरशतनामावलिः ॐ वराहवदनायै नमः ॐ वाराह्यै नमः ॐ वररूपिण्यै नमः ॐ क्रौढाननाय नमः ॐ कोलमुख्यै नमः ॐ जगदम्बायै नमः ्यै नमः ॐ विश्वेश्वर्यै नमः ॐ शङ्खिन्यै नमः ॐ चक्रिण्यै नमः ॐ ख नमः ॐ मुसलधारिण्यै नमः ॐ हलसकादिसमायुक्ताय नमः ॐ भक्तानाम् अभयप्रदायै नमः ॐ इष्टार्धदायिन्यै नमः ॐ घोरायै नमः ॐ महाघोरायै नमः ॐ महामायायै नमः ॐ वार्ताल्यै नमः ॐ जगदीश्वर्य नमः ओम अन्धे अन्धिन्यै नमः ॐ रुन्धे रुन्धिन्यै नमः ॐ जम्भे जम्भिन्यै नमः ॐ मोहे मोहिन्यै नमः ॐ स्तम्भे स्तम्भिन्यै नमः ॐ देवेश्यै नमः ॐ शत्रुनाशिन्यै नमः अष्टभुजायै नमः ॐ चतुर्हस्तायै नमः ॐ उन्मत्तभैरवाङ्कस्ताय नमः ॐ कपिललोचनायै नमः ॐ पञ्चम्यै नमः ॐ लोकेश्यै नमः ॐ नीलमणिप्रभायै नमः ॐ अञ्जनाद्रिप्रतिकाशाय नमः ॐ सिंहरूढायै नमः ॐ त्रिलोचनायै नमः ॐ श्यामलायै नमः ॐ परमायै नमः ॐ ईशान्यै नमः ॐ नीलायै नमः ॐ इन्दीवरसन्निभायै नमः ॐ घनस्तनसमोपेतायै नमः ॐ कपिलायै नमः ॐ कलात्मिकायै नमः ॐ अम्बिकायै नमः ॐ जयद्धारिण्यै नमः ॐ भक्तोपद्रवनाशिन्यै नमः ॐ सगुणायै नमः ॐ निष्कलाय नमः ॐ विद्यायै नमः ॐ नित्यायै नमः ॐ विश्वशङ्कर्य नमः ॐ महारूपाय नमः ॐ महेश्वर्यै नमः ॐ महेन्द्रितायै नमः विश्वव्यापिन्यै नमः ॐ देव्यै नमः ॐ पशूनाम् अभयङ्कर्यै नमः ॐ कालिकायै नमः ॐ भयदायै नमः ॐ बलिमांसमहाप्रियाय नमः ॐ जयभैरव्य नमः ॐ कृष्णाङ्गाय नमः ॐ परमेश्वर परमेश्वरवल्लभाय नमः ॐ सुधायै नमः ॐ स्तुत्यै नमः ॐ सुरेशान्यै नमः ॐ ब्रह्मादिवरधायिन्यै नमः ॐ स्वरूपिण्यै नमः ॐ सुराणाम् अभयप्रदायै नमः हदेहसम्भूताय नमः ॐ श्रोणीवरालसे नमः ॐ क्रोधिन्यै नमः ॐ नीलास्याय नमः ॐ शुभदायै नमः ॐ अशुभवारिण्यै नमः ॐ शत्रूणां वाक्स्तम्भनकारिण्यै नमः ॐ शत्रूणां गतिसम्भनकारिण्यै नमः ॐ शत्रूणां मतिसम्भनकारिण्यै नमः ॐ शत्रूणाम् अक्षिसम्भनकारिण्यै नमः ॐ शत्रूणां मुखस्म्भिन्यै नमः ॐ शत्रूणां जिह्म्भिन्यै नमः शत्रूणां निग्रहकारिण्यै नमः ॐ शिष्टानुग्रहकारिण्यै नमः ॐ सर्वशत्रुक्षयङ्कर्य नमः ॐ सर्वशत्रुसाधनकारिण्यै नमः ॐ सर्वशत्रुविद्वेषणकारिण्यै नमः ॐ भैरविप्रियायै नमः मन्त्रात्मिकायै नमः ॐ यन्त्ररूपायै नमः ॐ तन्त्ररूपिण्यै नमः ॐ पीठात्मिकायै नमः ॐ देवदेव्यै नमः ॐ श्रेयस्कर्ये नमः ॐ चिन्तितार्थप्रदायिन्यै नमः भक्तालक्ष्मीविनाशिन्यै नमः ॐ सम्पत्प्रदायै नमः ॐ सौख्यकारिण्यै नमः ॐ बाहूवराह्यै नमः ॐ स्वप्नवाराह्यै नमः ॐ भगवत्यै नमः ॐ ईश्वर्यै नमः ॐ सर्वाराध्यायै नमः ఓం య నమ సర్వోకాత్మికాయ నమ మహిషాసనాయ నమ నమః ఇది శ్రీ మహాహ్యష్టోత్తర సంపూర్ణం నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి